आपदापहाकारं दातां सर्वसंपदां लोकाभिराम श्रीराम भूयो भूयो नमामि सुमुखश्चेकदन्तश्च कपिलो गजकर्णिका संघोदरश्च विकटाविघ्नराजः धूमकेतुर्गणान्यक्षो बालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो वैरम्भस्कन्दपूर्वजा षोडशेतानि नामानि पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सकामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुवर्णं चतुर्भुजं सुदर्शनसन्ध्याये सर्वविघ्नोपशान्ते अभीप्सितार्थसिद्ध्यर्थं पूजतो यस्सुरासुरैः तस्मै श्रीमहागणाधिपतये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके गौरी नारायणी श्रीलक्ष्मी नारायणाभ्यां नमः हिरण्यगर्भाभ्यां नमः अरुन्धतीवशिष्टाभ्यां नमः श्री सीतारामाभ्यां नमः इष्टदेवताभ्यो नमः इष्टदेवाभ्यो पूर्ण पुष्कलाम्बा समेत धर्मशास्त्रा वेद विद्यो नमो नमः नमस्कारान् करोमि नमस्कारान् करोमि अक्षता दिस्को मुंडल गणपति गौरी देवी దగ్గర విశేష महागणाधिपतये नमः नमस्कारान् करोमि तथा च विजमान्यस्य विनियोगः वस्य जातवेदोपघ्नन्निर्तं मम शोकशमख्यमावः जीवनं च दिशो दिशा भूते भद्रं ब्रह्मरूपमन्धकार निवारय भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राहिमान् नरकान् घोरादिव्यज्योतिर्नमोऽस्तुते दीपाराधने विनियोगः ज्योतिष्पतिं स्वादारयामि गणपति स्वादारयामि सर्वदा भवन्ति स्वादारयामि वेदेभ्यमानान् स्वादारयामि दीपमानान् स्वादारयामि दीपाराधन मुहूर्तस्तु मुहूर्तोऽस्तु दीपदेवताभ्यो नमः गन्धाक्षतपुष्पाणिं प्रभ्यर्च दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योतिः प्रचोदयात् दीपदेवताभ्यो नमः नमस्कारान् करोमि नमस्कारान् करोमि तदाद वर्षद प्रार्चद प्रियमेधा स्वच्छदार्चन्दपत्रक उदपूर्णदुष्टवर्षदार्चद प्रार्चद नमस्कारान् करोमि तदादौ अपवित्र पवित्रो वा सर्वावस्थां कदापि वा स्मरेत् पुण्डरीकाक्षं सभाभ्याभ्यान्तरस्ये पुण्डरीकाक्षाय नमः हस्तं प्रक्षाल्य नेत्राचमानं कृत्वा చేదుర్చేసుకోండి చక్కగా హస్తం ప్రక్షాళ్య ఆచమ్య ప్రాణాయామ్య అమ్మ మీరు కూడా చేయండి సేమ్ ఇప్పట్లాగా చేతిలో నీళ్ళు పోసుకోండి కళ్ళకి నీళ్ళు పట్టుకోండి ఆచమ్య ప్రాణాయామ్య తీర్థం తీసుకోండి 3 సార్లు పెట్టు స్వామి ఇద్దరు కూడా చేయండి కేశవాయ స్వాహ ఓం కేశవాయ నమః ఓం నారాయణాయ స్వాహ ఓం నారాయణాయ నమః ఓం మాధవాయ స్వాహ ఓం మాధవాయ నమః ఓం గోవిందాయ నమః गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अतोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः वैरेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परमात्मने नमो नमः स्वामी भूमि ताकि नमस्कार చేసుకోండి पृथिव्या मेरा पृष्ठऋषि कूर्मा देवता सुतलं छन्दः आसने विनियोगः अनन्तासनाय नमः अक्षतल తీసుకోండి అక్షతల వాసన చూసి ఎడమ భుజం వైపు నుంచి వెనకాల ప్రవేశిస్తుంది उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषाम विरोधिन ब्रह्मा कर्म पूजा कर्म समारभेत् प्रणवस्यां परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः प्राणायामे विनियोगः प्राणायामे विनियोगः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योति प्रथमं ब्रह्म भूर्भुवस्वराव प्राणायामे विनियोगः हस्तं प्रक्षाल्य तथादौ अक्षतां पुष्पां गृहीत्वा संकल्पं करिष्यामः
स्वामी मम अनुकोंडि यजमान्यस्य उपात्त समस्त दुर्द विशिष्टाय शोभातितौ यजमान्यस्य अस्माकं श्रीमान् श्रीमतः गोत्रोद्भवस्य सोनबोइन गोत्रोद्भवस्य पुत्राय गणेश नामधेयस्याः यजमानस्य धर्मपत्न्याः मानिता नाम्याः अपर्णा नाम्याः हिमन्या नाम्याः मणिकण्ठा नामधेयस्याः सह कुटुम्बानां सपरिवाराणां सपुत्रकाणां सभान्तवानां संकल्पित श्री अय्यप्प स्वामी देवता गृह देवता इष्ट देवता परिपूर्ण अनुग्रह सिद्ध्यर्थं सह कुटुम्बानां धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मनोवांछ फल सिद्ध्यर्थं मम कुटुम्बानां सर्वमंगल व्याप्त्यर्थं मम ज्ञानतो अज्ञानतो कृतय सकल पाप दोष निवारण अर्थं मम आदि वन्द्यादि दशविध वन्द्य दोष निवारण अर्थं मम जन्मलग्न जन्मराशो नामलग्न नामराशो नाम नक्षत्र जन्म नक्षत्र वशात् ये ये ग्रहाः अरिष्टः स्थिताः स्थानेषु तेषां आय ग्रहाणाम् अत्यंत एकादश शुभफल प्राप्त्यर्थं मम गृहदेवता इष्टदेवता परिपूर्ण अनुग्रह पूर्वक तथादौ अनन्तरं संकल्पित अवभृत मंगल स्नान पूर्वक तथादौ शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदय अर्थंच स्वस्तिः पुण्याः वाचन पूर्वक गणपति गौरी आराधना पूर्वक पूजनंच मम संकल्पित गुरुमुखत धर्मशास्त्र उपदेश स्वीकरण पूर्वक दीक्षा पूजनंच मान्य सिद्ध संकल्प सिद्धिरस्तु तथास्तु आधा उपस्थितो ब्रह्मा मध्ये मातृगणाश्विता क्षौतसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अङ्गैः सहिता सर्वे कलशाम्बुसमाश्रितः अत्र गायत्री सावित्री सरस्वती शान्ति पुष्टि तुष्टि करी तथा आयातु देव पूजार्थं दुर्दक्षेकारका कलशेः तथावदे पवित्रे परिषुष्टते उत्तेरिग्नेषु वर्तते आपो विदकं विश्वा भूतान्यापप्रणमापो नमापो तमापः सम्राडापो विराडापः स्वराडापः छन्दाकुस्यापो ज्योतिकस्यापो सत्यमा सर्वा देवतापो भोर्भवस्वरापो गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याता पञ्चगङ्गा प्रकीर्तितः शुद्धजलाय विद्महे पाशास्ताय धीमहि तन्नो प्रचोदयात् कलिहस्तवर्णाय नमः गन्धाक्षरपुष्पाणि समर्पयामि कलिशोदकेन पूजाद्रव्याणि देवम् आत्मानं च सम्प्रोक्ष्य अपवित्र पवित्र वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यान्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः स्थलानि शरीराणि पूजाद्रव्याणि आत्मानि शुचिना भवन्तो गृह्णवन्तो शयधाम्यता निर्विघ्नसमाप्त्यर्थं गणपति गौरी देवता पूजने विनियोगः यान्नो చేతుల అక్షత తీసుకోండి గణపతికి గౌరీ దేవికి నమస్కారం చేయండి ఓం గణానాన్త్వా గణపతిం భవామహే కవిం కవీనాముపమశ్రవస్తమో జ్యేష్ఠరాజం బ్రహ్మాణాం బ్రహ్మణస్పదాన శృణవన్ నోతిభిస్సే దధాననం గణపతయే నమః गौरीर्विमाया सलिलानि अक्षते कपदे द्विपदे शादिष्पदे अष्टापदे नवपदे बभूव
तमसि सहस्राक्षरा परमेश्वरं आर्द्रिका चूर्णबिम्बेऽस्मिन् गौर्यै नमः अस्मिन् एष भोगेश महागणाधिपति देवताभ्यो नमः ओम भूः गणपति गौरीमावाहयामि ओम भुवः गणपति गौरीमावाहयामि ओम स्वः गौरी गणपतिमावाहयामि ओम भूर्भुवः स्वः गौरी गणपतिमावाहयामि यम सूर्यमच्चरन्तमनमते प्रणयान स्वस्तिः अमृतं वै प्राणः अमृतेदास्तानुपक्वयते स्वामिं सर्वजगन्नाथां यावत् पूजावसानकौ तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु गणपति गौर्यै नमः आवाहनं समर्पयामि प्रतिष्ठापनार्थाभरणाध्यक्षताभ्यां नमः ध्यायामि ध्यानम् आवाहनं समर्पयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि स्नानो ఇది చూపించేసి 3 సార్లు పాత్రలు వదిలేసేయండి पादयोः पाद्यं समर्पयामि हस्तेषु अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि स्नानो समर्पयामि 3 సార్లు గణపతికి గౌరీ దేవికి నీచండి ओम भोजिष्ठामय भुवादानगोर्जे ददानरः महेरणाय लक्षजे यवश्यवतमोऽसः तस्य भाले दरः हृदयेरममादरः तस्मादङ्गमामुखो यस्य क्षयाय जनमदा आपोजयथाजनः इति स्नानं समर्पयामि स्नानानन्तरं पयादि पञ्चामृतस्नानो पंचामृतं पयो नीलं पयो दधिकृतं मधु शर्करा मधु संयुक्तं स्नानार्थं प्रतिपश्यत पयादि पंचामृत स्नानं समर्पयामि पंचामृत स्नानानन्तरं पुनः शुद्धोदक स्नानं नमो व्रातपदये नमो गणपतये नमः प्रथमपदये नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसदाय वरदमूर्तये नमो नमः इति पुनः शुद्धोदकं समर्पयामि स्नानानन्तरम् आभरणार्थे विविधार्थे वस्त्रार्थे अक्षतां समर्पयामि अक्षतां समर्पयामि वस्त्रौ अधिवस्त्राः सुवसनानिरशाभिलेना सुदगः पूयमानः अभिचन्द्रावर्तमेनो हिरण्यः विश्वान् रहिनो देवसोमः वस्त्रोपवस्त्रार्थे इति कार्पासवस्त्रं समर्पयामि अलङ्कारणार्थे श्रीगन्धां धारयामि श्रीगन्धां धारयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करीशिनीः ईश्वरीकं सर्वभूतानां स्वामिहोपक्वये श्रियं श्रीगन्धां समर्पयामि हरिद्रा आरञ्जिता देवी सुगा सौभाग्यदायिनी हरिद्रान्ते प्रयच्छामि सुखं शान्तिं प्रयच्छ मे कुङ्कुमं काञ्चनं दिव्यं कामिनात् कामसम्भवां कुङ्कुमेन चिता देव ग्रहाण परमेश्वर हरिद्रा सहित कुंकुम द्रव्यानि समर्पयामि पुष्पार्थे आभरण अक्षतां समर्पयामि अक्षत प्राक्षत प्रियमेधा स्वच्छता अर्चन्द पत्रकावतपोरदृष्टवक्षता अक्षत प्राक्षत पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम गजाननाय नमः ओम बालचन्द्राय नमः ओम भक्तगण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम कुमारगुरवे नमः ओम श्री सिद्धि बुद्धिसहित महागणपतये नमो नमः नानाविध परिमलवत्र पुष्पाक्षतानि समर्पयामि नमः नमस्कारान् करोमि गौर्यै नमः कुङ्कुमार्चने विनियोगः ओम गौर्यै नमः ओम पद्मायै नमः ओम षष्ठै नमः ओम मेधायै नमः ओम स्वाहायै नमः ओम स्वधायै नमः ओम मातृभ्यो नमः ओम लोकमातृभ्यो नमः ओम धृत्यै नमः ओम तुष्टै नमः ओम पुष्टै नमः ओम आत्मनः कुलदेवतायै नमः ओम ब्राह्म्यै नमः ओम माहेश्वर्यै नमः ओम वैष्णव्यै नमः ओम वाराह्यै नमः ओम ऐन्द्रायै नमः ओम चामुंडाय नमः ओम सप्तमातृकाय नमः ओम षोडशमातृकाय नमः महागौर्यै नमो नमः नानाविध परिमल कुंकुमार्चन पूर्वक ऋतुकालोद्भव पुष्पां समर्पयामि धूपं दशांगं गुग्गुलो वेदं सुगन्धं च मनोहरं
कपिला कृत संयुक्तं धूपोऽयं प्रतिगृह्यता वनस्पत्यो भवे दिव्यै नानागन्धैः ससंयुता अग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यता साध्यं त्रिवच्च संयुक्तं वन्निना योगितमयो ग्रहाणमङ्गलं दीपं त्रैलोक्यदिविनापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने ग्राह्यमान् नरकाद्घोर दिव्यज्योतिनमोऽस्तुते साक्षात् कामिद प्रत्यक्षदीपं समर्पयामि धूपदीपानन्तरं शुद्धा आचमनं समर्पयामि अंशदा फलनैवेद्य निवेदयामि ॐ भूर्भुवः स्वः निवेदयामि दक्षिण सहित फलतांबूलं समर्पयामि तांबूल चरणानन्तरं शुद्धा आचमनं समर्पयामि कलशवन्दनार्थे दिव्यनीराजनदीपं दर्शयामि मंगलम सुमुखो देवा मंगलम चाकुवाहन मंगलम विघ्नराजाय मंगलम स्कंदपूर्वजाः मंगलम गणनाथाय मंगलम हरसूनवे मंगलम विघ्नराजाय विघ्नहरतेस्तु मंगलम महागणाधिपतये नमः गौर्यै नमः आनंद सुंदर दिव्य मंगल नीराजन दीपं दर्शयामि नीराजनानन्तरं शुद्धा आचमनं समर्पयामि रक्षान्धाय स्वरोषाय विद्महे वक्रतुण्डाय धीमहि तन्नो रुद्रः प्रचोदयात् गणाधिकाय विद्महे रुद्रपत्न्यै च धीमहि तन्नो गौरी प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिव मे अस्तु सदाशिव गणपति गौर्यै नमः वेदोक्त सुवर्ण दिव्य मंत्र पुष्पांजलि समर्पयामि नमः नमस्कारान् करोमि अक्षता पुष्पा समर्पयामि नमस्कारान् करोमि तथा पुनः पूजां च करिष्ये छत्रमाचार्यामि चामराभ्यां बीजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकनारोहयामि गजानारोहयामि अश्वानारोहयामि मूषिकनारोहयामि समस्त राज्योपचार शक्त्योपचार भक्त्योपचार देवोपचार पूजनेन सर्वात्मक सर्वं श्री विघ्नकर्ता महागणाधिपति देवता प्रियंता अनया संकल्पित गणपति गौरी देवता पूजनेन सर्वात्मक सर्वं श्री विघ्नकर्ता महागणपति गौरी देवता दिव्य चरणारविन्दार्पणमस्तु सुप्रीत सुप्रसन्न वरदा भव नमस्कारान् करोमि तथादौ इदमान् महागणपति गौरी देवता प्रसादेन शिरसा गृह्णामि शतमानं भवति शताय पुरुष शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति गणपति गौरी देवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु सकल कार्य दिग्विजयता फलप्राप्तिरस्तु तथास्तु निर्विघ्नेन समाप्त्यर्थं तथादौ शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च स्वस्ति पुण्यवाचन पूर्वक रक्षाबंधनम करिष्येत् ये केज पृथिवी मनायन्तरिक्षमे दिविदेभ्यः सर्वेभ्यो नमः रक्षाबंधनधिष्ठान देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनादक्षतां समर्पयामि स्नानो आभोज्यष्टामय भुव आनभोचेतदातनः महेरणाय चक्षुषे योगशिवतमोऽसः तस्य भाजेतनः औषधीरेव मातरः तस्मारङ्गमामवो यस्यक्षया जीर्णोदा आभोजनयसाजिनः रक्षाबन्धनधिष्ठान देवताभ्यो नमः स्नानं समर्पयामि इदं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि अमाकाशतत्त्वात्मने पुष्पं परिकल्पयामि यं वायुस्तत्त्वात्मने धूपं परिकल्पयामि रं तेजस्तत्त्वात्मने दीपं परिकल्पयामि रं अमृततत्त्वात्मने अमृतोपहार नैवेद्यं परिकल्पयामि संसर्वतत्त्वात्मने ताम्बूलादि सर्वोपचार पूजार्थे अक्षतां परिकल्पयामि नमः नमस्कारान् करोमि तथादौ रक्षाबंधन देवताभ्यो नमः ओम क्लीं कृष्णाय गोविंदाय गोपीजलवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मंत्र यंत्र तंत्र औषध अस्त्र शस्त्राण संहार संहार मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय ओम नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरीताय सर्वदीक्षोपरकराय ओम फट्पर ब्रह्मणे पराञ्ज्योतिषे नमः सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः चक्र प्रचोदयात् रक्षाबन्धनधिष्ठान देवताभ्यो नमः सुदर्शनमावाहयामि सर्वमावाहयामि अनन्तमावाहयामि
स्थापयामि पूजयामि नमः नमस्कारान् करोमि तथा विजमानस्य रक्षाबन्धनमहं करिष्ये कङ्कणधारणमहं करिष्ये तेन बद्धो बलिराजाधारवेन्द्र महाबलः तेन त्वां प्रतिबध्नामि रक्षय महाचलमाचल कङ्कणधारणे विनियोगः श्रियं वरदश्यमायुष्यमारोग्य शोभमानम् मक्ष्याते अनया श्रीजवान्यस्य गृहदेवता इष्टदेवता श्रीधर्मशास्त्र परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु तथास्तु तथादौ शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च स्वस्तिः पुण्यवाचनमहं करिष्ये प्रथमेन भूमिं सम्प्राप्य ॐ महीद्यो कृतमेचन इमं यज्ञं विवक्षदा विप्रदान भरे भविः ओषधयः सम्पदन्ते सोमेन सहराग्नः यस्मै करोति ब्राह्मणत्वं राजद्वारयामसे आकलिषे सुखावने पवित्रे परिषत्तते मेष वर्तते अभिवस्त्रान् सुवसनानि ऋषाभिजेन सुदगः पूयमानः अभिचन्द्राभक्तमेनो हिन्याः विश्वान् रथिनो देवसोमः अस्मिन् कलशे गन्धाक्षपूर्वक गंगे गंगात्रयेभ्यः इष्टलोकं सगच्छते अस्मिन् कलशस्तवर्णाय नमः जलमापूर्यात् तथादौ पञ्चामृतो ॐ आप्यायस्व समेतते विश्वदस्सोमवृष्ण्यो भवावाचस्य सङ्गते दधिक्रामन्नाकार्षम् इष्टोरश्वस्य वाजिनः सुरभिनामगाकरत् प्रणायोगं शिदारशद शुक्रवसिज्योतिरहतेजोऽसि देवावसविदात्मना पञ्चदेन पवित्रे नवदो सूर्यस्य रश्मिभिः मधुवाता धृतायते मधुक्षरन्त्यसिन्धवः माध्वीर्न सन्तोषसे मधुनक्तमुदोति मधुमत्पार्थिमगम्रजः मधुज्योतस्सुनप्पिता मधुमागं वनस्पतिर्मधुमागवः सूर्यः माध्वीर्गावो भवन्तुनः स्वादुप्रवस्तदिव्याय निर्महे स्वादेन्द्राय धनवेदनाम्ने स्वादिरविद्राय वरुणाय वायवे बृहस्पतये मधुमागमताभ्यः अजस्रा पञ्चामृतं समर्पयामि हरिद्रा सहित कुङ्कुमद्रव्याणि समर्पयामि गन्धां समर्पयामि दक्षिणं समर्पयामि देवान धूर्वे वर्धनं सहस्रेण शतेन च दक्षिणताम्बूलां समर्पयामि पूर्णावद्विपदापद सुपूर्णा पुनरापद अष्टेव विक्रिय शतमोर्जकं शतकृतम् आकलिषे शुद्धावते पवित्रे परिषज्यते उत्तेरिज्ञेष वर्तते नारीकेरं विक्षिप्य या फलनीर्य फलापुष्प या च पुष्पिणीः बृहस्पतिप्रसोदात् सानामुञ्चन्तु वकमसः नारीकेलफलेन वस्त्रं निधाय अक्षतां गृहीत्वा तदाध्यान्नो तत्त्वायामि ब्रह्माणा वन्दमान सुदाशः दक्षिणकलशे वर्णमावाहयामि स्थापयामि पूजयामि नमस्कारान् करोमि ॐ वास्तोऽस्पदे प्रतिजानि यस्मान् स्वामीशरमेव भवानः यद्वे महे प्रतिदन्न इषन्न एतद्युपदेशं चतुष्पदे अस्मिन् उत्तरकलशे वास्तुपरिसमावाहयामि स्थापयामि पूजयामि ॐ ब्रह्मादेवानां पदवीकवीनां शिरविप्राणां महिषामृगाणां श्रेणो रुद्रानागं स्वजर्जर्मनागं सोमं पवित्रपत्येतरे भन्न कलशे ब्रह्ममावाहयामि स्थापयामि पूजयामि वास्तुवर्ण ब्रह्मणे नमः ध्यायामि ध्यानं समर्पयामि असुनेते प्रणतस्माजुपरक्षक्षो प्राणमिहनो देहि भोगो जोक्वशेम सूर्यमुच्चरन्तमवदे नृयान स्वस्तिः अमृतं वै प्राणः अमृतेन स्नानमुपयुपयति स्वामिं सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रतिभावेन दिव्येऽस्मिन् कलशेऽस्मिन् सन्निधिं कुरु अस्मिन् कलशस्थवर्णाय नमः वास्तुवर्ण ब्रह्ममावाहयामि स्थापयामि पूजयामि ध्यानं समर्पयामि आवाहनार्थकातानभूष्य तथा पुनः महेरणायुष्टदेजोऽश्वतमोऽसः तस्य भार्यजनः वृषेवादरः तस्मारङ्गमाभवो यस्य क्षयान्वदा आभोजनीयदात्रः इति स्नानं समर्पयामि स्नानानन्तरम् अलङ्कारणार्थे आभरणार्थे यज्ञोपवीतार्थे वस्त्रार्थे अक्षतां समर्पयामि तथादौ श्रीगन्धान् धारयामि गन्धद्वारां दुरादर्शां नित्यपुष्टाकरीषणीं सर्वभूतानां तामेवोपये श्रीगन्धां समर्पयामि सुमङ्गलीर्यं वदोरिमागं समेतपश्यतां
सौभाग्यवस्मै दत्वायाला स्तम्भ्यवरेण या गंगोर्या सनिवालया रागा या सरस्वती मित्राणि महोदये वर्णानि स्वस्तये कुंकुमं काञ्चनं दिव्यं कामिनात् कामसम्भवं कुंकुमेन सदादेव ग्रहाण परमेश्वर हरिद्रा सहित कुंकुमद्रव्यान् समर्पयामि आभरणात् अक्षतां समर्पयामि ऋतुकालोद्भव पुष्पैः पूजयामि माल्यादीनि सुगन्धीनि माणिक्यां दीनवै प्रभो मया मृगाणि पूजार्थं पुष्पाणि प्रतिगृह्यता आयने देवपरायणे दूर्वारोहन्तपुष्पिणीः रथाश्च पुण्डरीः गानि समुद्रस्य गृहाय मे ऋतुकालोद्भव पुष्पां समर्पयामि अस्मिन् श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः आम्बानी हिरण्यगर्भाभ्यां नमः श्रीशजेवर्धनाभ्यां नमः श्री अनन्तदेवशिष्टाभ्यां नमः श्री सीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः गृहदेवताभ्यो नमः स्थानदेवताभ्यो नमः मातापितृभ्यो नमः चतुर्जोడి సమాగారి నాన్నగారి నమస్కారం చేసుకోండి ఇంటి దేవుడికి నమస్కారం చేసుకోండి మీ కులానికి ఉన్న దైవానికి కులదైవానికి నమస్కారం చేసుకోండి గురువు గారికి నమస్కారం చేసుకోండి ఇక్కడ వచ్చిన అయ్యప్పలకు స్వాములకు బ్రాహ్మణులకు చూసి నమస్కారం చేసుకోండి సర్వేభ్య బ్రాహ్మణేభ్య మహాజనేభ్య బంధుజనేభ్య వేదవిభ్య నమో నమః నమస్కారాన్ని కరోమి అతా కమలముదార్య పెద్దన వేలు తాకించాలి చిక్కెన వేలు అందులో మధ్యలో అక్షతలు వేయండి ఉత్తర కలశం తీసుకోండి కలశం తీసేసి కలశం చెంబు లేపాలి స్వామి చేతిలో పెట్టాలి వదిలేసాం మనం స్వామి హృదయానికి నుదుటికి 3 సార్లు తల కానించుకో హృదయాన్ని కానించుకో ఓం దీర్ఘానాగా జ్యోతిరస్త్రీణ విశ్వపదాని చ తేన ఆయుః ప్రమాణేన పుణ్యం పుణ్యాః దీర్ఘామాయురస్తు ఓం దీర్ఘానాగా జ్యోతిరస్త్రీణ విశ్వపదాని చ తేన ఆయుః ప్రమాణేన పుణ్యం పుణ్యాః దీర్ఘమాయురస్తు అమ్మ చెంబు తీసుకో అమ్మ చేతిలోకి నుదిరికి తలకి 3 సార్లు తాకించుకో అమ్మ దీర్ఘానాగా జ్యోతిరస్త్రీణ దీర్ఘమాయురస్తు तथादौ उत्तर कलशं दक्षिण हस्ते दक्षिण कलशं वाम हस्ते युगपति गृहीत्वा రెండు చేతులు ఇలా పట్టండి స్వామి అమ్మ అందులో స్వామి చేతులు అక్షతలు వేయండి స్వామి తీసే ఉత్తర కలశం దక్షిణ హస్తే దక్షిణ కలశం వామ హస్తే युगपति गृहीत्वा ఎడమ చేతిలో పెట్టేసుకో స్వామి శుభ్రం ఎడమ చేతిలో రావాలి రెండిట్ల నుంచి సన్నం దారం మెల్లిగా రెండు కలిపేసేసి వంచి అందులో నీళ్ళ దారం పోస్తుండాలి ప్లేట్లో సరేనా ओम शांतिरस्तु पुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अभिज्ञमस्तु आयुष्यमस्तु स्वस्ति शिवंकर्मणस्तु कर्मणां सेवा चिंता तदाजमानस्य अभिषेचेत अमीर का गुरुस्वामी चंद्रमें को पंद्रह చేతులు జోడించి నమస్కారం చేసుకోండి ఓం ఏన దేవా పవిత్రేణ ఆత్మానాం పునదే సదా తేన సహస్రధారేణ పావమాన్య ప్రత్యమ రాజా మధ్యం పవిత్రం శతోధ్యాపకం హిరణ్మయం తేన బ్రహ్మ విదో ఇంద్రశ్రేదే సహమాపరాగో శోభస్వస్యావరణస్య వేశ్యా యమో రాజా ప్రవితా పునాదు మాం జాతవేద మోచేత్యా పునాదు చెప్పండి అనండి ఓ
ఏం చేయాలా ఫేవరెట్
అక్కడ పోయి Thank you.
देखो नहीं रिकॉर्डिंग చేస్తాం అదే అన్న
అది
రాత్రి 2 విమానం देवा पवित्रेण आत्माना पुनदे सदा तेन शास्त्रधारेण भावमान्य पुनत्तमा राजावत्यं पवित्रो सदाद्याभिरन्वयो तेन ब्रह्मविदोमयो भूतं ब्रह्मविदोमयो सह मापुनादो सोमस्यावरस्यमीत्या यमो राजा प्रविदा पुनातमा जातवेदा भूतेत्या पुनादो तस्नेः मन्याविदत्तसरसाय मन्यरिद्रो मन्यदेवा सदेवा मन्यहोता वर्णो जातवेदाः मन्यं विशेषदे मानशेर्य पाहिना मन्यातवसा सजोषाः अवेः मन्यातवसस्तवेः सायुजा विजयशत्रोण अवित्रः वृत्रः दस्यावसोऽन्याभरात्मकः त्वं हि मन्योऽभिभूत्योद स्वयं घोर्भावरेतो अस्मितवसर्वाः ताविसस्य प्रदेदः मन्योर्जयेनः स्वादुर्वरदेयाः यमेः अयन्तेः प्रतिजयसोहरे ईश्वरायः अन्याः वज्रणविभावावत्सहः पदस्य नृतमोद्यावेः अभिप्रेः दक्षिणतो भवे अमित्रः అయిపోయిందా వాటర్ ఫోటో కోసం చూడు స్వామి ఈశ్వరణమయ్యప్ప థ్యాంక్ యూ अभिवस्त्रान्
दर्शना निर्विषाविदेन सुदिगः पूयमानः कविचन्द्रावर्तमेन हिरण्यः विश्वा अधिना देवसोमः मया श्री पुत्रभद्राते सिद्धात्मा समस्तं समर्पयामि भव आदित्यादिपतेजोर्भव विष्णोर्श्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव इमे स्ये पद्महस्ते सुगन्धे वक्षस्थले पुण्यसजायमाने प्रबोधमाने विगम्यमाने पुत्रै पौत्रै श्रीवर्धदा दीर्घामायुः शतमानं भवति అమ్మ ఇక్కడ మంగళారతి స్వామి ఇవ్వండి చేసి వస్త్రాలు కొత్తగా కట్టుకున్నా స్వామి